संस्कृत EPG पाठशालायाम् अहं भवतां सर्वेषां स्वागतं करोमि। मम नाम रमाकांत पाण्डेयः। मदीयं कार्यक्षेत्रं काशीक्षेत्रं। काशीतः अहम् आगतोऽस्मि। तत्र काश्यां काशी हिंदू विश्वविद्यालयस्य व्याकरणविभागे अहं नियुक्तः। तत्र व्याकरणमहं पाठयामीति मम परिचयः। श्रीमद्भिः यत्र ध्येयम् अत्र किमस्माभिः पठनीयं, कं विषयम् आश्रित्य तत्र अध्ययनं करणीयम् इत्यत्र एकः विषयः मया प्रस्तूयते। सावधानेन सर्वैः भाव्यं। तत्र भर्तृहरि अभिमत शब्द तत्व विमर्शः इति विषयः अस्माभिः निश्चितः। भगवान् भर्तृहरिः कीदृशं शब्दस्य स्वरूपं स्वीकरोति, व्याकरणस्य गंभीरः अयं विषयः। बहुधा तावत् भर्तृहरिः एतस्मिन् विषये प्रतिपादयति, स्वीयं सिद्धान्तम् उपस्थापयति। तत्र भर्तृहरिः शब्दस्वरूप प्रतिपादने स्वीयं तात्पर्यं वाक्यपदीये तावत् विक्षिपति। यत् एकं प्रक्रियाभेदैः बहुधा प्रविभज्यते तद् व्याकरणम् आगम्य परं ब्रह्माधिगच्छति। एकं किमपि तत्त्वं परमतत्त्वं ब्रह्मतत्त्वं यत् प्राप्य जीवः आनन्दी भवति। किन्तु तच्च तत्त्वं किमस्तीति तदा भर्तृहरिः कथयति। तत्तत्त्वं शब्दतत्त्वं। शब्दतत्त्वं सम्प्राप्य जीवः सतचित आनंदस्वरूपो भवति। किंतु तत्शब्दतत्त्वं प्रक्रियाभेदेन व्यवहारभेदेन अनेकं रूपं तावत् तत्तत्त्वं लभते। यथा वेदांत सिद्धान्ते सच्चित आनंदस्वरूपः परमात्मा मायावशात् लीलावशात् अनेकं रूपं तावत् बिभर्ति। तथैव एकं तत्त्वं प्रक्रियाभेदेन बहुधा तावत् प्रविभज्यते। तत्तत्त्वं तस्य तत्त्वस्य अनेके विभागाः भवन्ति। किन्तु यदि तस्य तत्त्वस्य ज्ञानम् अस्माभिः क्रियेत तदा अवश्यं कश्चन आनन्दाधिगमः स्यात्। तर्हि तच्च तत्त्वं किमस्ति तदा भर्तृहरिः तावत् बोधयति शब्दस्वरूपं। तर्हि अवश्यम् अस्माभिः अत्र अध्येयं भर्तृहरिः शब्दस्य कीदृशं स्वरूपं स्वीकरोति। भर्तृहरिः तावत् यादृशं शब्दस्वरूपं स्वीकरोति, मन्येऽहं पतञ्जलिरपि तादृशमेव शब्दस्वरूपं स्वीकरोति। कश्चन भेदः नास्ति। कतिपय आधुनिकैः वैयाकरणैः एवं समुद्घोष्यते यत् भर्तृहरिः तावत् भिन्नं शब्दस्वरूपं स्वीकरोति, पतञ्जलिस्तावत् भिन्नं शब्दस्वरूपं स्वीकरोति। किन्तु तेषाम् आधुनिकानां विचाराः सर्वथा आपातरमणीयाः। ते सर्वथा व्याकरण संप्रदाय विरुद्धाः तेषां विचाराः। अतः अत्र तेषां ग्रहणं न करणीयम्। तयोः आचार्योर्मध्ये कश्चन विसंवादः नास्ति। शब्दस्य स्वरूपं भगवान् पतञ्जलिः यादृशं निर्दिशति, भर्तृहरिः तादृशमेव स्वरूपं विशदयति, वैशद्येन वर्णयति। तर्हि भगवान् पतञ्जलिः बहुवारम् आकरे शब्दस्य स्वरूपम् औपाधिकं शब्दस्वरूपं निरुपाधिकं वा शब्दस्वरूपं तैः बहुवारं तावत् प्रपञ्चितम्। औपाधिकं निरुपाधिकं तत्र ध्वनिवशात् स्थौल्यात् भवति। भर्तृहरिः तादृशमेव करोति। तर्हि भगवान् पतञ्जलिः सर्वप्रथमं निरूपयति। तपरस्तत्कालस्य इति सूत्रव्याख्यावसरे तैः निर्दिशति शब्दः स्फोटः, अस्फोटः शब्दः। यदि स्फोटः शब्दः तर्हि स्फोटः परावाक्स्वरूपः, पश्यन्ति वाक्स्वरूपः, मध्यमा वाक्स्वरूपः वा। यदि परायाः वाचः व्याकरणे तावत् व्यवहारविषयत्वं नास्ति। इदं व्याकरणं पश्यन्ति वाचः एव आरब्धं भवति। परायां पदपदार्थस्य प्रकृतिप्रत्यय विभागस्य दर्शनं न भवति। तच्च अत्यन्तं सूक्ष्मा वाक् वर्तते इति। सूक्ष्माति सूक्ष्मतमा वाक् विद्यते इति। तस्याः वाचः वाची वा तत्त्वस्य अनुभवः। तर्हि अनुभवः एव
ऋषिः एव कश्चन आनुभविकः एव जनः तां वाचं तावत् अनुभवति। अतएव भर्तृहरिः त्रय्या वाचः परमं पदमिति अनेक तीर्थभेदायाः इत्यादि रीत्या तिस्रः तावत् वाचः भवन्ति इति भर्तृहरिः प्रतिपादयति। परायाः उल्लेखः तैः न कृतः। कृतश्चेत् परमं पदमिति परशब्देन परायाः उल्लेखः कृतः। यदि पश्यन्ति वाचः आरभ्य पश्यन्ति वाचः वैखरीं यावत् वाग्व्यापारः क्रियते तदा शनैः शनैः अस्माकं भेदः तावत् नश्यति। परायां वाचि वयं गच्छामः तस्याः अनुभवः भवति। एवं क्रमेण शब्दः स्फोटः शब्दः ध्वनिः शब्दगुणः इति रीत्या शब्दस्य शब्दतत्त्वस्य यदेकं प्रक्रियाभेदैः बहुधा प्रविभज्यते इत्यादि एकपदेन प्रतिपादितस्य शब्दस्वरूपस्य तैः निर्वचनं कृतं। यदि तादृशस्य शब्दस्वरूपस्य निर्वचनं तैः कृतं तर्हि तस्य उपकारकः प्रकाशकः कथं सः शब्दः अनुभवपथि आगच्छति तदा कथयति ध्वनिस्तु शब्दगुणः। अयं ध्वनिः शब्दप्रकाशकः शब्दव्यञ्जकः। तर्हि शब्दव्यञ्जको ध्वनिः वर्तते। ध्वनिस्फोटयोः मध्ये व्यञ्जव्यञ्जकभावः संसर्गः। अयं स्फोटः यस्य निरूपणं शब्दतत्त्वेन अस्माभिः क्रियते तस्यैव स्फोटस्य वाक्तत्त्वस्य विभागः क्रियते तर्हि तस्य स्फोटस्य व्यञ्जकस्तावत् ध्वनिः विद्यते। तर्हि नादस्य क्रमजन्मत्वात् न पूर्वः न परश्च सः। यः स्फोटः ध्वनिना प्रकाशितो भवति सः तस्मिन् स्फोटे कश्चन क्रमः न विद्यते। क्रमवान् नास्ति किन्तु दिग्दर्शनं क्रमस्य भवति। यथा घटः घ आ टा आ इति क्रमः दृश्यते किन्तु स्फोटे कश्चन क्रमः एव नास्ति। क्रमरहितः सः स्फोटः तत्र अनुभवगम्यः। यस्य स्फोटस्य प्रकाशकः ध्वनिः तस्मिन् स्फोटे कश्चन क्रमः न विद्यते। वाग्व्यवहारे लोकव्यवहारे क्रमस्य प्रतीतिः प्रकाशकवशात् भवति। यतो हि क्रमवत्ता तावत् ध्वनौ वर्तते। ध्वनिः क्रमवान् अस्ति। ककारः खकारः गकारः एवं भूतः यः क्रमः घ आ टा इति यः क्रमः सः क्रमः ध्वनेः क्रमः वर्तते इति। ध्वनिगतं क्रमम् आश्रित्य अयम् अक्रमः स्फोटः क्रमवान् भवति। तर्हि नादस्य क्रमजन्मत्वात् न पूर्वः न परश्च सः। अयं पूर्वः एतस्मात् अनन्तरम् अयं परः। घकारः पूर्वः तदुत्तरः अकारः तदुत्तरः अयं तदुत्तरः अयम् एवं व्यवहारः अपि अस्फोटे नास्ति। तर्हि यादृशी क्रमवत्ता परिलक्ष्यते सर्वापि क्रमवत्ता ध्वनिगता एव। अस्फोटे तावत् क्रमो न विद्यते। अतएव भर्तृहरिः निर्दिशति नादस्य क्रमजन्मत्वात् न पूर्वः न परश्च सः। अयं पूर्वापरीभाव व्यवहारः पूर्वोत्तरीभाव व्यवहारः तत्र तस्मिन् स्फोटे नास्ति। अक्रमः क्रमरूपेण भेदवान् इव जायते। नादस्य क्रमजन्मत्वात् न पूर्वः न परश्च सः। अक्रमः क्रमरूपेण भेदवान् इव जायते। अयं नादः क्रमवान् वर्तते। क्रमेण उत्पत्स्यमानः उत्पद्यमानश्च अयं नादः किन्तु तस्मिन् स्फोटे न क्रमः विद्यते न वा पूर्वापरीभाव व्यवहारः। पूर्वः परः इति खण्डः अपि भवितुं नार्हति। अक्रमः क्रमरूपेण अयम् अक्रमः तथापि क्रमरूपेण प्रतीयमानः। अयम् अभिन्नः ध्वनिना सह केचन कथयन्ति भेदः केचन कथयन्ति अभेदः इति बहूनि मतानि सन्ति किन्तु भेदवान् इव शब्दस्य प्रयोगः भर्तृहरिणा क्रियते। तस्मात् भेदवान् इव वस्तुतः वास्तविकः भेदः नास्ति। अस्फोटनादयोः मध्ये कश्चन वास्तविकः भेदः नास्ति। भेदवान् इव भेदः तत्र न विद्यते किन्तु भेदवान् इव अयं स्फोटः प्रतीयमानो भवति इति रीत्या शब्दात्मकं शब्दतत्त्वं भर्तृहरिः प्रतिपादयति। तर्हि भगवान् भर्तृहरिः स्फोटलक्षणविषये पतञ्जलिं तावदनुसरति। भगवान् पतञ्जलिः स्फोटः शब्दः ध्वनिस्तु शब्दगुणः। तर्हि व्यञ्जव्यञ्जकभावरूपसंसर्गस्य उपस्थापनं पतञ्जलिः करोति इति। तथैव नादस्य क्रमजन्मत्वादिति रीत्या भर्तृहरिरपि व्यञ्जव्यञ्जकभावम् उपस्थापयति। उपकार्योपकारकभावम् उपस्थापयति। कश्चन भाष्यकारेण सह कश्चन विसंवादः न दृश्यते। एवमेव तत्र यानि यानि दृष्टान्तानि भाष्ये समागतानि तप्रस्तुतकालस्य सूत्रे भेरी आघातरूपः दृष्टान्तः
भेरियाघातः भेरियाघातः एतत्पर्यन्तं ततः एतत्पर्यन्तं ततः एतत्पर्यन्तं गच्छति। अनेन तावत् भेरियाघात रूप दृष्टान्त माध्यमेन अस्फोटस्य अनित्यत्वं कैश्चित् कल्पते, तत्तु न समीचीनम्। कथं? दृष्टान्त दार्ष्टान्तिकयोः यस्मिन् कस्मिन् अंशे एव साम्यं भवति, सर्वांशे साम्यं न भवति। अन्यथा दृष्टान्त दार्ष्टान्तिक कथनम् असंगतं स्यात्, दृष्टान्ततैव न स्यात्। तर्हि दृष्टान्त दार्ष्टान्तिक स्थले सर्वत्रापि यद् किञ्चित् अंशे एव साम्यं, यथा चन्द्रः इव मुखम् इत्यत्र न हि चन्द्रमुखयोर्मध्ये सर्वतो भावेन साम्यं, केवल आह्लादजनकत्वे एव साम्यं, अन्यत्र सर्वत्र तु वैषम्यमेव। तथैव भेर्याघात रूपः यः ध्वनिः, तद्ध्वनेः अल्पत्वं बहुत्वं जज्जद्भाष्यकृता प्रतिपादितं, तदनुसारं शब्दः एधते। यत् प्रतिपादितं तत्तु सर्वं ध्वनि वशादेव प्रतिपादितं, न तु तावत् शब्दः एधमानः वर्धमानः अल्पत्व विशिष्टः वा इति एतत् सर्वं नास्ति। तर्हि दृष्टान्त दृष्टान्तिकम् आश्रित्य तस्य अनित्यत्वं स्फोटस्य इति न कल्पनीयं। यत् भगवान् भाष्यकारः तावत् चिन्तयति भिन्नं तावत् स्फोटं, भर्तृहरिस्तावत् चिन्तयति भिन्नं तावत् स्फोटम् इत्तु समीचीनं नास्ति। भर्तृहरि पतञ्जलि मध्ये तावत् कश्चन विसंवादः नास्ति, अहं वारं वारं तावत् पाठयामि। किंच यदेकं प्रक्रियाभेदैः बहुधा प्रविभज्यते तद् व्याकरणम् आगम्य परं ब्रह्मादिगच्छति। यत् प्रक्रियाभेदेन तस्य भेदाः प्रकल्पिताः, एवमेव तच्च एकं यत् अस्फोटात्मकं शब्दतत्त्वं तच्च किमस्ति तदा भर्तृहरिः प्रतिपादयति। तदेव शब्दतत्त्वं यत् शब्दतत्त्वं महाभाष्यकारेण कल्पितं पस्पशाह्निके महाभाष्ये। तर्हि पस्पशाह्निके महाभाष्ये भगवान् पतञ्जलिः एनोच्चारितेन सासना लाङ्गूल ककुदुखुर विषाणिनां सम्प्रत्ययो भवति। एतद् लक्षणेन यः शब्दः लक्षितः, यः स्फोटः तैः परिष्कृतः निर्धारितः, तादृशः एव स्फोटः भर्तृहरिभिः तावत् स्वीक्रियते। एवञ्च तत्र एनोच्चारितेन ककुदुखुर विषाणिनां सम्प्रत्ययः भवति स शब्दः इति एतस्य भाष्यव्याख्यावसरे वैयाकरणशिरोमणिः कैयटः व्याचष्टे। वैयाकरणास्तु वर्णातिरिक्तस्य शब्दस्य वाचकत्वम् इच्छन्ति इति कैयटस्य इदं वाक्यं। वर्णातिरिक्तस्य अखण्डस्य अस्फोटात्मकस्य शब्दस्य वाचकत्वम् इच्छन्ति वैयाकरणाः। तर्हि वर्णातिरिक्तस्य शब्दस्य वाचकत्वम् इच्छन्ति वैयाकरणाः इति कथनेन तावदागच्छति कश्चन वर्णातिरिक्तः नित्यः निरवयवः विभुश्च कश्चन शब्दः, यः शब्दः यदेकं प्रक्रियाभेदैः इति भर्तृहरिणा एकपदेन गृहीतः, सा एव शब्दः पतञ्जलिः एनोच्चारितेन इति एन शब्देन गृहीतः। यदेकं प्रक्रियाभेदैः इति एकपदेन यादृशः शब्दः भर्तृहरिणा गृहीतः, तादृशः एव एन शब्देन स्फोटात्मकः शब्दः पतञ्जलिनापि गृहीतः। अनयोर्मध्ये कश्चन विसंवादः न विद्यते। सामञ्जस्यम् उपस्थापयामि, शृण्वन्तु भवन्तः। तर्हि वर्णातिरिक्तस्य शब्दस्य वाचकत्वं भवति। तर्हि वर्णातिरिक्तः शब्दः कः वर्तते? यः शब्दः खलु वाचकः। वाचकः इति अर्थप्रकाशकः। यदि अर्थप्रकाशकः सः शब्दः स एव स्फोटः, तर्हि प्रथमेन लक्षणेन तावत् अस्फोटं परिष्करोति, अस्फोटं लक्षयति भगवान् पतञ्जलिः। द्वितीयं यत् लक्षणं तैः कृतं तत् आसु विनाशी यः ध्वनिः वर्तते, तादृशानाम् आसु विनाशिशालीनां ध्वनीनां वाचकत्वं तैः अङ्गीकृतं। भर्तृहरिणापि ध्वनेः सर्वत्र वर्णनं कृतमिति। एवं रीत्या उभयोः आचार्ययोः परस्परं सामञ्जस्यमस्ति। तर्हि इदानीं भर्तृहरि अभिमतं शब्दतत्त्वं किमस्ति? तदा भर्तृहरिः कथयति अस्फोटात्मकं यत् शब्दतत्त्वं तत् शब्दात्मकमेव शब्दतत्त्वमेव तत्र अस्माकं सिद्धान्तः। किन्तु सः विभुः निरवयवः उत्पत्ति विनाशिरहितः सर्वविकल्पातीतः अक्षराणां निमित्तत्वेन निमित्तिनोरभेदात् अक्षरम् अविनाशी इत्यर्थः। एवं रीत्या तावत्
स्वयमेव भर्तृहरिः स्वकीये वृत्तौ तावत् स्वकीयाया वृत्तिः तस्यां वृत्तौ तावत् सर्वं व्याचष्टे भर्तृहरिः कथयति अनादिनिधनं ब्रह्म शब्द तत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः प्रतिज्ञातं तैः शब्दस्वरूपं दिग्दर्शितं तैः कीदृशं शब्दस्य स्वरूपम् अस्माभिः प्रतिज्ञातम् अनादिनिधनम् आदिश्च निधनं चैति आदिनिधने न विद्येते आदिनिधने यत् तत् अनादिनिधनं यत्र उत्पत्तिः अपि नास्ति यत्र विनाशः अपि नास्ति सर्वथा उत्पत्ति विनाशरहितं शब्दात्मकम् अर्थप्रकाशकं वृषभस्वरूपं वर्षणादिति वृषभः तादृशं वृषभस्वरूपं शब्दात्मकं शब्दतत्त्वं तैः स्वीकृतम् एवञ्च तत्र सर्वपरिकल्पातीतं तैरुक्तं सर्वपरिकल्पा सर्वविकल्पातीतं यावन्तोपि विकल्पाः व्यावहारिकाः विकल्पाः ध्वनिकृताः विकल्पाः प्राप्ताः तेषु सर्वेषु विकल्पेषु इदं शब्दतत्त्वम् अतीतं विद्यते रहितं विद्यते अक्षराणां निमित्ततया जानि जानि अक्षराणि सन्ति तेषु तेषु अक्षरेषु सर्वेष्वपि अक्षरेषु इदं शब्दतत्त्वं निमित्तभूतं निमित्तत्वं तस्मात् निमित्त निमित्तिनोर अभेदात् एतस्य शब्दतत्त्वस्य अक्षरत्वम् अविनाशित्वं तावत् अस्माभिः प्रतिपाद्यते तस्मात् इदम् अविनाशी यद्यपि अनादि निधन इति कथनेनैव उत्पत्ति विनाशराहित्य इत्याकारक अर्थ प्रतिपादनेनैव अविनाशित्वं सुतरां सिद्धं पुनः अविनाशित्व प्रतिपादयितुम् अक्षरपदस्य उपादानं किमर्थं पद्ये तदा पौनरुक्त्यापत्तिः तदा वक्तव्यम् एवं नास्ति अक्षरत्वम् अश्नोतीति अक्षरं नक्षरम् अक्षरमिति नहीं एवं नास्ति यदि नक्षरम् अक्षरम् एतत् अस्मिन्नर्थे भर्तृहरेः तात्पर्यं स्यात् तर्हि अविनाशित्वरूपस्य अर्थस्य प्रतीतिः अनादिनिधन शब्देनैव स्यात् पुनः पौनरुक्त्यापत्तिः अक्षरपदस्य वैयर्थ्यं स्यात् तदा अक्षरपदमपि परिष्करणीयं तैः परिष्कृतं वृत्तौ यत् असुव्याप्तौ इति धातुना तावत् अक्षरशब्दस्य निष्पत्तिः तत्र अक्षरं व्यापकम् इत्यर्थः न केवलम् उत्पत्तिविनाशरहितं निर्व्यापकम् अपि तु उत्पत्तिविनाशरहितं सर्वविकल्पातीतम् अक्षरं व्यापकं निमित्तत्वात् शब्दात्मकं ध्वनिभूतानां शब्दानां निमित्तत्वात् ध्वन्यात्मकाः ध्वनिस्वरूपाः लोके व्यवहृताः यावन्तोपि शब्दाः सन्ति तेषु सर्वेषु शब्देषु अयं नित्यभूतः विभुः निरवयवः शब्दः निमित्तः अतः निमित्तत्वेन एतस्यापि शब्दात्मकता अन्यथा शब्दात्मकता अपि नास्ति सर्वथा समाधिगम्यः अयं शब्दः एवं रीत्या सर्वविकल्पातीतं परितीतम् अनादिनिधनं ब्रह्म शब्दतत्त्वमिदक्षरम् एतस्मादेव ब्रह्मणः सर्वस्यापि जगतः प्रक्रिया आविर्भावः तावत् भवति इदमपि शब्दतत्त्वं जगदाकाररूपेण तावत् आत्मानं बिभर्ति इदमेव शब्दतत्त्वम् एकोऽहं बहुश्यामि इति श्रुत्या अनेकात्मकं रूपं स्वीयं तावत् विस्तृतं रूपं तावत् बिभर्ति विस्तृतं रूपं करोति तर्हि प्रपञ्चेन सह तादात्म्याध्यासः एतद् अतिरिक्तं किमपि नास्ति इति कृत्वा भर्तृहरिः शब्दाद्वैतवादं प्रतिष्ठापयति तर्हि शब्दाद्वैतवाद प्रतिष्ठापने आचार्यस्य भर्तृहरेः तात्पर्यम् आसीत् एतत् शब्दाद्वैतवादमेव आश्रित्य भगवत्पादः शङ्कराचार्यः अद्वैतवादं तावत् प्रतिष्ठापयति स्म तत्र मूलभूतं केवलं शब्दाद्वैतवादः एव मूलभूतं शब्दाद्वैतवाद तत्त्वमेव आसीत् तादृशं तत्त्वम् आश्रित्यैव ब्रह्माद्वैतवादस्य प्रतिष्ठापना तैः कृता इति वैयाकरणानां तावत् चिन्तनमस्ति भर्तृहरि अभिमत शब्दतत्त्व विमृष्टौ विशेषरूपेण सर्वापि प्रक्रिया इत्यस्य अर्थः आविर्भावः अर्थभावेन अर्थात्मिका सृष्टिः अर्थभावेन इत्यस्य अर्थः घटपटाध्यात्मना अर्थभावेन घटपटाध्यात्मना अर्थभावेन सर्वस्यापि प्रपञ्चस्य प्रक्रिया आविर्भावः सिद्ध्यति आगच्छति विवर्तते अन्यथा रूपेण इदं जगत् प्रतीयमानं भवति ब्रह्मणः आगतं यज्जगत् एतस्यापि अर्थात्मकस्य जगतः
उपादान कारणीभूतम जद ब्रह्म तत्वम शब्दात्मकम शब्दद्वयत् अद्वयत स्वरूपम तस्मादेव ब्रह्मणः संपूर्णमपीदम जगत विवर्तभूतम अन्यथा रूपेण प्रतीयमानम असन्नपि असत्यमपि व्यवहार दशायां सत्यात्मना तावत् प्रतीयमानं भवति। परमार्थ दशायां किमपि नास्ति। शब्द ब्रह्मातिरिक्तं शब्दद्वयातिरिक्तं किमपि नास्ति, किंतु व्यवहार दशायां असन्नपि असत्यपि सत्य रूपेण प्रतीयमानं स्वप्न विषय प्रतिभासवत्। यथा स्वप्ने अनेकाः विषयाः आगच्छन्ति, किंतु तेषां सर्वेषां विषयाणां तत्र सत्यैव नास्ति, विषयाः तावत् न सन्ति। ते सर्वेपि विषयाः आगच्छन्ति स्वप्ने प्रतिभासमाना भवन्ति, किन्तु जागृतावस्थायां यथा सर्वे विषयाः तावत् मिथ्याभूता भवन्ति, तथैव यावत् तादृशस्य शब्दतत्त्वस्य शब्दब्रह्मणः भानं न भवति, यावत् तावत् पर्यन्तं जागतिकाः सर्वे विषयाः तावत् दृश्यमानाः अनुभूयमानाः व्यवहार रीत्या तावत् आगच्छन्ति। एवं रीत्या विवर्तते इति प्रयोगः भर्तृहरिणा तावत् कृतः। अन्यथा रूपेण प्रतीयते इत्यस्य तात्पर्यं तर्हि स्वयमेव भर्तृहरिः विवर्तवादम् उपस्थापयति, कथयति स्वरूपात् अप्रच्युतस्य भेदानुकारेण असद् अविभक्त अन्य रूपोपग्राहिता विवर्तः स्वरूपाद प्रच्युतस्य। स्वरूपेण तावत् यः प्रच्युतो न भवति, यस्य विवर्तः सः स्वरूपेण प्रच्युतो न भवति। भेदानुकारेण यस्मात् विवर्तः यस्य विवर्तः तेन सह भेदः न वर्तते, किन्तु भेदानुकारः भेद सदृशः। भेदानुकारेण असत्य तस्य विवर्तभूतस्य पदार्थस्य सत्यत्वं नास्ति। असत् अविभक्त तस्माद् अविभक्तः, तथापि अन्य रूपेण उपग्राहिता विद्यते, भिन्न रूपेण उपग्राहिता विद्यते। तो भिन्न रूपेण उपग्राहिता जस्य विद्यते स एव तस्मात् विवर्तः, सः विवर्तः अन्यथा रूपेण प्रतीयमानः अतात्विको अन्यथा प्रथा विवर्तितुदीरितः इति विवर्तस्य स्वरूपं तत्र टीकासु विद्यते। अतात्विको अन्यथा प्रथा विवर्त इत्युदीरितः इत्यादि रीत्या तत्र भर्तृहरिणा तावत् विशिष्टस्य शब्दस्य एकः शब्दः सम्यक् ज्ञातः सुष्ठु प्रयुक्तः स्वर्गे लोके च कामदुग् भवति इति रीत्या शब्दः तैः परिभाषितः। एवं शब्द परिभाषणे भर्तृहरिः शब्दद्वयं परिकल्पयति। श्रोत्री वक्तृभेदेन शब्दद्वयं परिकल्पयति, अथवा ध्वनि अर्थ प्रकाशक शब्दयोः मध्ये शब्दद्वयं परिकल्पयति। यद्यपि एतादृशी परिकल्पना महाभाष्ये नागता, तत्कारणं किं? महाभाष्यस्य तात्पर्यं स्फोट प्रतिपादने नास्ति, सूत्राणाम् अन्वाख्याने। तस्मात् प्रसंगवशात् यत्किमपि आगतं तैः व्याख्यातं, किन्तु भर्तृहरिः शब्दमेव उद्दिश्य इदानीं व्याचष्टे। तस्मात् एतेषां निरूपणे शब्दस्यैव प्राधान्यमिति कृत्वा विशेषतः शब्दमेव प्रतिपादयति। शब्दद्वयं तैः तावत् प्रतिपादयति, कथयति। द्वा उपादान शब्देषु शब्दो शब्दविदो विदुः एको निमित्तं शब्दानाम् अपरोर्थे प्रयुज्यते। तर्हि द्वा उपादान शब्देषु शब्दः शब्दविदो विदुः एको निमित्तं शब्दानाम् अपरोर्थे प्रयुज्यते। तर्हि उपादान शब्देषु द्वौ शब्दौ, द्वा उपादान शब्देषु शब्दौ शब्दविदो विदुः। तर्हि द्वौ उपादान शब्देषु द्वौ शब्दौ शब्दविदः वैयाकरणाः विदुः जानन्ति। तर्हि द्वा उपादान शब्देषु शब्दौ शब्दविदो विदुः एको निमित्तं शब्दानाम् अपरोर्थे प्रयुज्यते यदुक्तं भर्तृहरिणा, तेन नूतन सिद्धान्तः तावत् आगच्छति शब्दस्वरूप निर्वचने। उपादान शब्देषु उपादान शब्दस्य प्रयोगः भर्तृहरिणा तावत् कृतः। द्वौ उपादान शब्देषु द्वौ शब्दौ। तर्हि उपादान शब्देषु मन्येऽहं शब्दः उपादान भूतः भवति, तर्हि अवश्यं प्रपञ्चं प्रति यथा ब्रह्मणः अभिन्न निमित्तोपादानत्वं परिकल्पते, तथैव घटपटाद्यात्मक सृष्टिं प्रति प्रपञ्चं प्रति शब्दस्यापि अभिन्न निमित्तोपादानत्वम् अस्माभिरपि परिकल्पते। तर्हि
यदि अभिन्न निमित्तोपादानम उपादान कारणीभूतम शब्द तत्वम उपादानम इत्यस्य तात्पर्यमस्ति यस्मात् कार्यम उत्पद्यते यस्मात् कारणात् तस्मिन्नेव कारणे यदि तत्कार्यम लीयते तदा तत्कारणम तत्कार्यम प्रति उपादान भूतं कारणम मन्येहम उपादानस्य स्वरूपम। तर्हि यथा यस्मात् संयन्ति संविशन्ति प्रविशन्ति इत्यादि श्रुतिः विद्यते, यस्मात् ब्रह्मणः इदं जगत् आगच्छति तस्मिन्नेव ब्रह्मणि संविशति। तर्हि अनया श्रुत्या ब्रह्मणः उपादानत्वं तावत् सिद्धं भवति। यदि ब्रह्मणः उपादानत्वं तथैव अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन, अर्थभावेन विवर्तते घटपटाद्यर्थभावेन तावत् विवर्तते, तर्हि विवर्तोपादानं विवर्तोपादानभूतं तत्त्वं शब्दतत्त्वमेव। तादृशं शब्दतत्त्वम् उपादानभूतं यद्वर्तते तस्मिन् उपादाने शब्दे द्वौ शब्दौ तावत् वैयाकरणाः जानन्ति, विदुः, शब्दविदो विदुः। एकः शब्दानां निमित्तः एकश्च अर्थे तावत् प्रयुक्तो भवति। एको निमित्तं शब्दानाम् अपरः अर्थे प्रयुज्यते, व्यवहाराय प्रयुज्यते, अर्थबोधनाय प्रयुज्यते। तर्हि श्रोतृवक्तृभेदेन यदि परिकल्पते कारिकार्थः तर्हि यदि वक्ता यः शब्दं तावत् वदति तादृशं ध्वन्यात्मकं परश्रवणगोचरीभूतं शब्दस्वरूपं श्रोता शृणोति। तस्मात् परश्रवणगोचरीभूत वैखर्यात्मकं शब्दं श्रुत्वा श्रोतुः आभ्यन्तरे यः आन्तः स्फोटः वर्तते सः स्फोटः उद्बुद्धः भवति। अक्रमः सः स्फोटः, क्रमरहितः सः स्फोटः उद्बुद्धः। स एव क्रमरहितः नादैः आहतः स्फोटः यदा उद्बुद्धः तदा उद्बुद्धः सः स्फोटः शनैः ध्वनिना तावत् रूषितः सन् वही चेदागच्छति तदा अन्यः कश्चन तं शब्दं शृणोति, अन्यथा क्रमरहितं आन्तस्फोटं तावत् श्रोता एव अनुभवति। तदा तस्य श्रोतुः आन्तः एव अर्थस्य प्रत्यायनं भवति। तस्मात् श्रोतुः आन्तस्फोटः यः वर्तते सः अर्थे प्रयुज्यते इति कृत्वा उच्यते। तदा अर्थप्रत्यायकः श्रोतुः आन्तः तावद् अक्रमः स्फोटः विद्यते। तम् अक्रमं स्फोटं प्रति यः वक्ता अस्ति तस्य यः वक्तुः यः ध्वनिः विद्यते, वैखर्यात्मकः ध्वन्यात्मकः शब्दः विद्यते, सः शब्दः श्रोत्रिस्थ आन्तस्फोटं प्रति तस्य शब्दस्य निमित्तत्वं कल्पते। एवं रीत्या तत्र ध्वनि अस्फोटयोः निमित्तिभावः। एकः निमित्तं शब्दानाम्, एकः शब्दानाम्, एकः ध्वनिः, ध्वनिः शब्दानां निमित्तम्, आन्तःशब्दानां, वक्तृस्थितशब्दानां, श्रोतृस्थितशब्दानाम्, अक्रमः क्रमरहितः यः शब्दः तेषां शब्दानां सः ध्वनिः तावत् निमित्तः वर्तते। एको निमित्तं शब्दानाम् अपरः यदि अपरपदेन वैखर्यात्मकः ध्वनिः अङ्गीक्रियते तदा लोकव्यवहाराय परश्रवणगोचराय परश्रवणगोचरीभूतः शब्दः तं श्रोतारम् अर्थं तावत् बोधयति, तस्य अर्थस्य प्रत्यायकत्वम् इति रीत्या तत्र द्वा उपादान शब्देषु शब्दौ शब्दविदो विदुः एको निमित्तं शब्दानाम् अपरोऽर्थे प्रयुज्यते इति रीत्या भर्त्यरिः तावद् निमित्ति भावम् अङ्गीकृत्य एकः स्फोटः शब्द स्फोटात्मकस्य शब्दस्य स्फोटः शब्दः तैः व्यवस्थापितः। एवं ध्वनिस्फोटश्च शब्दानां ध्वनिः तु खलु लक्ष्यते अल्पो महासके सांचित् उभयं तत्स्वभावतः कथयति। ध्वनिस्फोटश्च शब्दानां मध्ये ध्वनिः भवति, अस्फोटः भवति। ध्वनिस्तु खलु लक्ष्यते बोध्यते। शब्दानां मध्ये यः स्फोटः ध्वनिः तत्र स्फोटः तावत् आन्तरः वर्तते। पश्यन्ति वाग्भूतः यदि वर्तते तदा स एव जानाति अनुभवकर्ता, न अन्यः कोऽपि तम् अनुभवति। एवं रीत्या ध्वनिः तावत् लक्ष्यते, ध्वनिस्तु खलु लक्ष्यते। यः ध्वनिः वर्तते स एव तावत् लक्ष्यते बोध्यते अर्थ प्रतिपाद्यते। किन्तु अल्पो महाश्च केषाञ्चित् यदल्पत्वं महत्त्वं यत् प्रतीयमानं वर्तते शब्देषु तत्सर्वम् अर्थप्रत्यायक लौकिकार्थ श्रवणगोचरीभूतत्वम् अल्पत्व महत्व विशिष्टत्वम् एतद् उभयं तत्स्वभावतः
ध्वनेः स्वभावः वर्तते, न तु अल्पत्वं महत्त्वं तादृशस्य एकत्वस्य भेदरहितस्य सजाति विजाति स्वगत भेद शून्यस्य तस्य शब्दतत्त्वस्य तत्र नास्ति अल्पत्वं न वा महत्त्वम्, एकं विशिष्टं तावत् तत्त्वं तत्र वर्तते इति कृत्वा तैः भर्तृहरिभिः स्वकीयः स्फोटः साधितः। तैरुक्तम् आन्तस्य स्फोटस्य तत्र चर्चा तैः कृता। अरणिस्थं यथा ज्योतिः प्रकाशान्तरकारणं तदवत् शब्दो विबुद्धिस्तः श्रुतीनां कारणं पृथक्। तैरुक्तम् अरणिस्थं यथा ज्योतिः प्रकाशान्तरकारणं, यथा अरणौ वह्निः तावत् अत्यन्तं सूक्ष्मतया तावत् स्थिता भवति, अत्यन्त सूक्ष्मापि तत्र स्थिता वह्निः घर्षणं रूपं निमित्तं प्राप्य आगच्छति, प्रकाशान्तरं प्रति कारणं भवति। एकः प्रकाशः अरणौ संस्थितः, सः अरणौ संस्थितः प्रकाशः प्रकाशान्तरं प्रति कारणं भवति। तदवत् शब्दोऽपि बुद्धिस्थः, तथैव बुद्धौ स्थितः यः अक्रमः क्रमरहितः पूर्वापरिभावरहितः, बुद्धौ स्थितः यः बौद्धिकः बुद्धिष्ठः बौद्धः यः कश्चन स्फोटात्मकः शब्दः, सः शब्दः श्रुतीनां लोकः जं जं शब्दं शृणोति तत्तश्रूयमाणं शब्दं प्रति बुद्धिस्थः शब्दः तावत् निमित्तः भवति श्रूयमाण शब्दं प्रति। तर्हि बौद्धिक आन्तस्फोटं प्रति श्रूयमाण शब्दस्तावत् निमित्तः, ध्वनिस्तावत् निमित्तः। एवं क्रमेण ध्वनिस्फोटयोर्मध्ये निमित्त निमित्ति भावः अभिव्यंग्य अभिव्यंजक भावः संसर्गः परिकल्पितः इति रीत्या मया तत्र भर्तृहर्यभिमत अस्फोट तत्त्वं शब्द तत्त्वम् इति विषयम् अंगीकृत्य अध्यापनं कृतं। मन्येऽहम् एतत् अपूर्वम् एतत् विशिष्टं शब्द तत्त्वं श्रुत्वा सर्वेषां महान् लाभः संजातः इति भर्तृहरि पतंजलि इत्यनयोर्मध्ये कश्चन विसंवादः न विद्यते इत्यस्मिन् विषयेऽपि तावत् दृष्टिः मया उपस्थापिता। उभयोः अभिमतस्फोटतत्त्वं शब्दतत्त्वं च मया उपस्थापितम् इति सर्वं विविच्य सर्वेभ्यः धन्यवादान् दत्त्वा प्रदाय च अहं विरमामि। धन्यवादाः।